वसुदेवसुतं देवं कंसचानूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं। भगवतः श्रीकृष्णस्य चरणारविन्दे नमस्कारान् समार्पयामि। अद्यापि उपमालङ्कारदृष्ट्या भगवद्गीता श्लोकान् स्वीकृत्य वयं पश्यामः। एवं प्रथमः श्लोकः इन्द्रियाणां हि चरतां यन्मनोनुविधीयते तदस्य हरति प्रज्ञां वायुर्नावमिवाम्भसि। इंद्रियाणां हि चरतां यत् मनः अनुविधीयते तत् अस्य हरति प्रज्ञां वायुः नावम् इव अंभसि। मनः इंद्रियाणां विषये अथवा इंद्रियाणां कारणेन चरताम् इंद्रियाणां चरतां नाम चञ्चलत्वमस्ति। तादृश इंद्रियाणां पृष्ठतः मनः गच्छति, अनुविधीयते, अनुधावति, अनुगच्छति। यदा मनः इंद्रियवशात् अथवा इंद्रियाणां कारणेन आकृष्टं भवति, तेन कारणेन अस्य प्रज्ञां हरति। यस्य मनः इंद्रियाणां वशं भवति नाम विषयैः आकृष्टं भवति मनः, तदा तस्य प्रज्ञां हरति, तस्य प्रज्ञां हरति। अत्र मनः अनुविधीयते, पृष्ठतः गच्छति, अनुधावति, अनुगच्छति इत्यर्थः। तदा इंद्रियाणां पृष्ठतः चञ्चलयुक्तानाम् इंद्रियाणां पृष्ठतः यदा मनः अनुगच्छति, धावति, अनुधावति, तदा प्रज्ञां हरति। तद् यः अस्ति तस्य विवेकं नयति। नाम यदा इन्द्रियनिग्रहः न भवति तदा मनुष्यस्य प्रज्ञा गच्छति, नाम विवेकत्वं गच्छति, विवेकत्वस्य नाशः भवति। कथमिव इति उदाहरणं वदति। वायुः नावम् इव अंभसि। अंभसि जले, समुद्रे वा नदी मध्ये वा अन्य कुत्रचित् जलाशये नौका अस्ति। तत्र यदा वायुः वाति, वायोः बलात् तद्दिशिम् उद्दिश्य गच्छति,
नौका नौकायाः चलनं वायुमार्गेण गच्छति। यत्र वायुः बलात् आकर्षणं करोति तत्रैव गच्छति, नियन्त्रणं न भवति। अतः यत्र वयं गन्तुमिच्छामः तत्र गन्तुं न शक्नुमः। अतः मनः प्रज्ञां हरति। इन्द्रियवशं गतं मनः प्रज्ञां हरति। कथमिव? वायुः इव। अंबसि जले नौका अस्ति, नौकायाः चलनं वायुमार्गेण गच्छति। नाम यत्र वायुः वाति, येन मार्गेण वायुः वाति वेगेन, तेन मार्गेण एव नौकायाः चलनं भवति। अतः वायुः नावं यथा हरति नयति तथा मनः प्रज्ञां नयति। अतः अत्र मनः उपमेयमस्ति। तत् किं करोति? तत् हरति। कां हरति? प्रज्ञां हरति। प्रज्ञां हरति। मनः प्रज्ञां हरति। उपमानं किं? वायुः हरति। वायुः नावं हरति, नौकां हरति। अतः उपमेयं मनः, उपमानं वायुः, हरति इति सादृश्यम्। इव इति उपमावाचकम्। यथा वायुः अंबसि, कारणं नौका जले एव भवति किल, यथा वायुः अंबसि नौकां हरति तथा मनः प्रज्ञां हरति इति अत्र उपमानेन। वायुबलात् अन्यत्र नौका यथा गच्छति, नाम नियन्त्रणं न भवति। इच्छानुसारं यत्र वयं प्राप्तुम् इच्छामः तत्र नौकायाः गतिः न भवति। वायुमार्गेण एव गच्छति। वायुः यत्र वाति तत्र एव गच्छति। वायुबलात् आकृष्टा भवति नौका। एवं प्रज्ञा अपि आकृष्टा भवति, इच्छानुसारं प्रज्ञा न भवति। अतः मनुष्यः विवेकत्वं न प्राप्नोति यदि मनः इन्द्रियवशं भवति, तदा विवेकत्वं न भवति। अतः विवेकस्य नाशः भवति। प्रज्ञां हरति, नयति, अन्यत्र नयति। अतः अज्ञाने एव वयं भवामः, ज्ञानं न प्राप्नुमः, ज्ञानमार्गेण वयं गन्तुं न शक्नुमः इति श्लोकस्य तात्पर्यमस्ति। अग्रिम श्लोकः यथैधांसि समिद्धोऽग्निः भस्मसात् कुरुतेऽर्जुन ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते तथा। वायुः पूर्वस्मिन् श्लोके, अस्मिन् श्लोके अग्निः। यथा एधांसि समिद्धः अग्निः भस्मसात् कुरुते ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते तथा। यथा तथा तेन कारणेनैव वयं ज्ञातुं शक्नुमः। अत्र
उपमालङ्कारः अस्ति इति। अत्र उपमेयं ज्ञानाग्निः सर्वाणि कर्माणि भस्मसात् कुरुते। ज्ञानाग्निः यदि ज्ञानं भवति, यदा ज्ञानप्राप्तिः भवति तदा सर्वाणि कर्माणि नश्यन्ति एव। भस्मसात् करोति, भस्मरूपेण करोति, भस्मरूपं प्राप्नोति नाम नश्यति इत्यर्थः। तस्य कर्मफलं न भवत्येव। ज्ञानं यदा प्राप्नोति तदा कर्मं सर्वं कर्माणि गच्छन्ति इति। अतः ज्ञानाग्निः सर्वाणि कर्माणि भस्मसात् करोति। ज्ञानाग्निः इति उक्तवान् उपमेये। अतः उपमानं वदति अग्निः भस्मसात् करोति। तत्र किमस्ति? कस्य भस्मीकरणं करोति? एधांसि काष्ठानि इत्यर्थः, इन्धनानि। अग्नौ इन्धनं यदा स्थापयामः, काष्ठं स्थापयामः, तदा किं भवति? तत्रापि अग्निः भवति, काष्ठस्य नष्टं भवति, भस्ममेव भवति अवशिष्टम्। अतः अग्निः कथमस्ति? अग्निः ज्वलन् अस्ति। समिद्धः अग्निः, ज्वलन् अग्निः किं करोति? भस्मसात् कुरुते, भस्मीकरणं करोति। एधांसि काष्ठानि। अग्निः समिद्धः अग्निः एधांसि भस्मसात् करोति, भस्ममयं करोति। यथा समिद्धः अग्निः एधांसि भस्मसात् कुरुते तथा ज्ञानाग्निः सर्वाणि कर्माणि सर्वकर्माणि भस्मसात् कुरुते। उपमेये ज्ञानाग्निः, उपमाने अग्निः, सादृश्यं भस्मसात् करोति कुरुते। यथा तथा इति उपमावाचकम्। वाक्यरूपेण एव अत्र उपमानं पृथक् उपमेयं पृथक् इति दत्तमस्ति। यथा समिद्धः अग्निः एधांसि भस्मसात् कुरुते तथा ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते इति अत्यंत सरल रूपेण उपमालङ्कारस्य प्रयोगः अत्र कृतः अस्ति। अत्र अग्निः उपमानमस्ति, ज्ञानाग्निः उपमेयमस्ति। भस्मसात् कुरुते तदेव सादृश्यं, यथा तथा उपमावाचकम् एकवारं पुनः दृष्टवन्तः। एवं वायुः उपमानरूपेण स्वीकृतः, अत्र अग्निः उपमानरूपेण स्वीकृतः। अग्रिमश्लोके जलम् अत्र स्वीकृतमस्ति। ब्रह्मण्याधाय कर्माणि संगं त्यक्त्वा करोति यः लिप्यते न स पापेन पद्मपत्रमिव अम्भसा।
पापेन न लिप्यते सः सः पापेन न लिप्यते कः यः ब्रह्मणि आधाय संगम त्यक्त्वा कर्माणि करोति सः नाम ब्रह्मणि रतः ब्रह्म विषये एव तस्य चिन्तनमस्ति ध्यानमस्ति ब्रह्म विषये ध्यानपरः अतः तेन कारणेन सः किं करोति संगम अन्य विषयेषु तस्य आसक्तिं बन्धं त्यजति संगम त्यक्त्वा किं करोति कर्माणि करोति अतः यत् कर्म अस्ति तत् करोति एव किन्तु तत्र बन्धः नास्ति कर्मबन्धः नास्ति आसक्तिः नास्ति फलम् उद्दिश्य न करोति कर्तव्यम् इति कारणेन करोति निष्काम्यम् इति वदामः किल निष्काम्यकर्म इच्छा नास्ति काम्यं नास्ति तद् काम्यं कर्म न अतः यः ब्रह्मरतः ध्यानपरः अस्ति संगम त्यक्त्वा कर्माणि करोति सः पापेन न लिप्यते पापवशः न भवति पापात् विमुक्तः भवति कथमिव पद्मपत्रम् इव अंभसि पद्मपत्रं वयं जानीमः पद्मपत्रं तत्र यदा जलबिन्दवः तिष्ठन्ति तत्र संबन्धः एव न भवति तिष्ठति अनन्तरं पतति तत्र लेपनं न भवति आर्द्रत्वं न भवति पद्मपत्रस्य आर्द्रत्वं न भवति उपरि जलबिन्दवः गच्छन्ति किन्तु तत्र सैकतरूपेण इदानीं वदामः तैलमस्ति तैलं यदा हस्ते स्थापयामः किं भवति तत्र स्नेहत्वं भवति किन्तु यदा पद्मपत्रे जलं भवति तत्र स्नेहत्वं न भवति इतस्ततः चलति किन्तु तत्र स्नेहत्वं न भवति एवं ब्रह्मरतः यः अस्ति कर्मणि तस्य स्नेहत्वं न भवति बन्धः न भवति अतः ब्रह्मरतः कर्माणि करोति सः ब्रह्मरतः कर्माणि करोति तेन कारणेन पापेन न लिप्यते सः पापसम्बन्धः न भवति नाम पापं गच्छति इत्यर्थः पापानि विनश्यन्ति इत्यर्थः अतः अत्र उदाहरणे अंबसा न लिप्यते पद्मपत्रं नाम तत्र स्नेहत्वं न भवति केवलं तिष्ठति तावदेव एवमेव कर्म करणीयम् एवमेव करोति तस्य फलविषये इच्छा एव नास्ति बुद्धिः एव नास्ति ब्रह्मरतस्य कार्यकरणे कर्म आचरणे तस्य बुद्धिः ब्रह्मविषये एव भवति किन्तु कर्मफलविषये न भवति यथा पद्मपत्रम् इव अंभसा
अंबसा न लिप्यते, पद्मपत्रम अंबसा न लिप्यते। एवं ब्रह्मरतः यद्यपि कर्माणि करोति तथापि पापेन न लिप्यते। अतः अत्र उपमेयम् अस्ति ब्रह्मरतः, उपमानम् अस्ति पद्मपत्रम्, सादृश्यम् अस्ति न लिप्यते। ब्रह्मरतः यदा कर्माणि करोति सः पापेन न लिप्यते। पद्मपत्रम् अंबसा न लिप्यते। अतः अत्र सादृश्यं न लिप्यते इति। इव इति उपमा वाचकम्। अतः अत्रापि उपमालङ्कारः अस्ति। प्रसिद्धम् उदाहरणमस्ति पद्मपत्रम् इव अंबसा। पद्मपत्रे यदि जलं भवति, जलस्य पद्मपत्रस्य स्नेहभावः न भवति, केवलं तिष्ठति इति। एवमेव ब्रह्मवरस्य कर्मविषये आसक्तिः न भवति। एवम् अत्र उक्तमस्ति उपमालङ्कारः। इतोपि एकः श्लोकः। कश्चिन्नो भय विभ्रष्टः छिन्नाभ्रम् इव नश्यति, अप्रतिष्ठो महाबाहो विमूढो ब्रह्मणः पथि। कश्चित् उभय विभ्रष्टः छिन्नाभ्रम् इव नश्यति, अप्रतिष्ठः महाबाहो विमूढः ब्रह्मणः पथि। ब्रह्मणः पथि अप्रतिष्ठः मूढ़ात्मा, विमूढः उभयभ्रष्टः भवति। उभयभ्रष्टः भवति, तेन कारणेन तस्य नाशः। उभयभ्रष्टः विमूढात्मा अथवा विमूढः नश्यति। उभयं नाम अत्र योगमार्गात् भ्रष्टः भवति, अनन्तरं कर्ममार्गात्। ब्रह्मविषये तस्य आसक्तिः एव नास्ति, अनन्तरं तस्य कर्ममार्गमपि त्यजति, अनन्तरं योगमार्गमपि त्यजति। अतः योगमार्गस्य त्यागः अपि भवति, योगमार्गात् त्यक्तः भवति, भ्रष्टः भवति। एवं कर्ममार्गात् अपि भ्रष्टः भवति। यद्यपि कर्ममार्गम् आश्रयति, कर्ममार्गस्य फलम् अनुसरति, प्राप्नोति। यदि योगमार्गम् अनुसरति, योगमार्गस्य भवति, किन्तु तस्य भ्रमणमस्ति। यत्किमपि भवतु तत्र ब्रह्मविषये, ब्रह्ममार्गे, ब्रह्मणः पथि, ब्रह्ममार्गे यदि गच्छति तदा भवति। किन्तु सः तत्रापि आसक्तिं न प्रकटयति, तेन कारणेन उभयभ्रष्टः भवति। उभयभ्रष्टः भूत्वा नश्यति, तस्य पुरोगतिः नास्त्येव। कथमिव? छिन्नाभ्रम् इव। अभ्रं नाम अत्र मेघः। आकाशे मेघः अस्ति, यदा वायुः बहु वेगेन वाति किं भवति? विच्छिन्नः भवति, विकीर्णः भवति वायुः। तदा वृष्टिः अपि न भवति,
आकाशे तस्य स्वरूपमपि भवति। आकाशे मेघस्य स्वरूपं नश्यति, अनन्तरं मेघे विद्यमान जलमपि अधः न पतति, अतः तस्य निष्फलं भवति, निरर्थकं भवति तस्य कर्म। एवमेव ब्रह्मणः पथि यः अप्रतिष्ठः भवति तस्य इह सुखमपि गच्छति परसुखमपि गच्छति। इह पर सुखात् भ्रष्टः भवति। अतः अत्रापि उपमालङ्कारः उक्तः अस्ति। उपमेयं विमूढः नाम कीदृशः सः, किमर्थं सः विमूढः अस्ति? ब्रह्मणः पथि अप्रतिष्ठितः अस्ति, ब्रह्ममार्गं न अनुसरति। तेन कारणेन कर्ममार्गात् भ्रष्टः, योगमार्गात् अपि भ्रष्टः, उभय विभ्रष्टः। तेन कारणेन तस्य जीवनं सार्थकं न भवति, निरर्थकमेव भवति। अतः नश्यति, विमूढः नश्यति। कथमिव? छिन्न अभ्रमिव, छिन्नाभ्रम् इव। विमूढः उपमेयम्, अत्र अभ्रं मेघः उपमानं, नश्यति सादृश्यम् इव इति उपमावाचकम्। एवं अत्यंत सरल उपमानैः गभीरः विषयः प्रतिपादितः, निरूपितः, बोधितः। अतः उपमालङ्कारस्य वैशिष्ट्यं किम् इत्युक्ते अत्यंत सारल्यं, सरलतया अर्थबोधः तस्य वैशिष्ट्यमस्ति। अतः भगवद्गीतायामपि भगवान् व्यासमहर्षिः अथवा भगवान् श्रीकृष्णः उपमालङ्कारप्रयोगेन गभीरान् अर्थान् सरलतया प्रतिपादितवान् अस्ति। एवं अन्यत्रापि एतादृश उदाहरणानि सन्त्येव। यदा समयः भवति तदा अन्यान् श्लोकान् अपि वयं पश्यामः। अद्य श्लोकचतुष्टयेन वयं समापनं कुर्मः। अहं पूर्वं यथा उक्तवान्, वेदान्तदृष्ट्या तत्त्वदृष्ट्या अहं विमर्शनं न कृतवान्, केवलम् उपमालङ्कारदृष्ट्या अहं श्लोकस्य अर्थं प्रतिपादितवान्। व्याख्यानग्रन्थेषु पश्यन्ति चेत् वेदान्तदृष्ट्या तत्त्वार्थः प्रतिबोधितः भवति। तु अत्र अस्माकं विचारः तु अलङ्कारविचारः। अतः अलङ्कारदृष्ट्या एव मया स्पर्शः कृतः इत्युक्त्वा भवन्तः सर्वे कुशलिनः इति चिन्तयामि। इतोपि अग्रिमवर्गेषु अलङ्कारशास्त्रे विद्यमान अन्य अलङ्काराणां विषये अपि चिन्तनं कुर्मः, परिशीलनं कुर्मः इत्युक्त्वा विरमामि।
वदतु संस्कृतं जयतु भारतं। नमस्कारः।